ओम श्री कृष्णाय परमात्मने नमः श्रीमद् अथ प्रथमो अध्यायः अर्जुन विषाद धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामका पांडवाश्चैव किमकुर्वत संजय संजय उवाच दृष्ट्वा तु पांडव व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं द्रुपदपुत्रेण तव शिष्येन धीमत अत्र शूरा भीमार्जुनसमायुधि युयुधानो विराटश्च

निवोvarthetaद्विजोत्तमा नायक मम शयस्य संज्ञार्थम तान् प्रवीमिते भवान् भीष्मस्य कर्णस्य कृपस्य समितिं जयः अश्वथामा विकर्णस्य सौमदत्तस्तथैवच अन्ये च बहुशूराः मदर्थे त्यक्त जीवताः सर्वे युद्ध विशारद अपरियाप्तं तदस्माकं बलं भीष्माभिरक्षितं भी पर्याप्तं विरमेतेषां बलं भीमाभिरक्षितं भी अयनेषु च सर्वेषु यथा भागम अवस्थिताः भीष्ममेवाभिरक्षन्तु भी भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्धः सिंहनादंबिनद्योच्चैः शंखनरत्नो प्रथापवान् तत शंखाश्च भेर्यश्च वनवानक गोमुखाः सह सैवाभ्य हन्यन्त सशब्दस्तु मुलो भवत् तत स्वेतैर्हयेर्युक्ते महतस्यन्तने स्थितौ माधव पाण्डवश्चैव दिव्यौ शंखौ प्रदत्मतुः पाञ्चदन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दथ्वो महाशङ्खं भीमकर्मावृगोदरः अनन्तविजयं राज कुन्तीपुत्रो युधिष्ठिरः नकुलस्सह देवस्य सुखो शमनिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः सृष्टद्युम् नो विराटश्च सात्यकिश्चापराजितः त्रिपदौ द्रौपदेयाश्च सर्वश पृथिवी पते सौभद्रश महाबाहु शंखा दु पृथक पृथक सगोशोथाष्ट्रण हृदया निव्यतरयत नभश्य पृथिवी चुमलो व्यनुनादय अथ व्यवस्थिता दृष्ट थातराष्ट्रां कपिध्वज प्रवृत्ते शस्त्र संपाते धनुर्द्यम्य पांडव तदा वाक्यम इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्छुत यावदेता निरीक्षेहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योध्यमानानवेक्षेहं यैतेत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच

पुत्रान् पौत्रां सखिंstdcः स्वशिरान् धुरदस्यैव सेनयोरुभयोरपि तान् समीक्ष सकमन्तेह सर्वान् बंधूनावस्थितान् कृपया परया विष्टः विशीदं निरमप्रवीत् अर्जुन उवाच तुश्वेमम स्वजनं कृष्ण युयुत्सम स्वउपस्थितम् सीदन्ति मम गात्राणि मुखञ्च परिशुष्यति वेपथुष्य शरीरे मे रोमहर्षस्य जायते गाण्डीवं स्रंसते हस्तात् त्वक्षैव परिदह्यते न च शक्नोम्यवस्थातुं क्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्ष्ये विजयं कृष्ण नजराज्यम सुखानि च किन्नो राज्येन गोविंद किं भोग जीवितेन वा येषा मध्ये कांक्षितं नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणा त्यक्त्वा धनानि च आचार्या पितर पुत्राः तथैव पितामहाः मातुला श्वशुरा पौत्राः श्याला संबंधिनः तथा एतान्नहन्तुमिच्छामि थोपि मधुसूदन अभीत्रोक्यराज्य हेतु कि मृत निहतराष्न का प्रीतनादना पापमेवाश्रिएदस्मा हेतायि तस्मा व्यम हंत धाबाधवान्वनमं कथम हखिन्या माधव यद्यप्येन पश्य लोभोपहत चेतस क्षयत मित्रोहे च पाठक कथम न ज्ञेमस्म पापास्मर्तियृत प्रपश्यनश्य कुलधर्मा सनातना धर्मे नस्ते कुलं कृष्ण अधर्मोत अधर्मा अभी प्रदश्य कुलस्त्रियः स्त्रिषु दुष्टाश्ने जायते वर्ण संकरहा संकरो नरकायवा कुलग्नानाम कुलस्यता पतंतिपितरो पितरो शाम लुप्तपिंडो तक अक्रिया हा दोषेरेते कुलग्नानाम वर्ण संकरकारक गई हि उत्साह जन्तेजाति धर्माहा शाश्वता हा उत्सन्ना कुलधर्मानाम मनुष्यानाम जनातना नरकेन्न ये

ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो अध्यायः